नमस्कार दोस्तों, आप सभी का स्वागत है मेरे YouTube channel PMTS to trust में। और मैं हूं आप सभी का इकलौता और प्यारा दोस्त डॉक्टर मनीष त्रिपाठी। आप सभी के साथ आज उपस्थित हूं एक नए विषय को लेकर के, मेघदूतम, जो महाकवि कालिदास विरचित है। और उसमें पूर्व मेघ में श्लोक वाचन क्रम में मैं आप सभी के सामने उपस्थित हूँ। मैंने यह विचार किया कि क्यों न इस श्लोक को पढ़ करके आप सभी के सामने रख दिया जाए, ताकि आप सभी इसको श्रवण करते रहें, जिससे याद हो जाए और पढ़ने पर यह ज़्यादा क्लियर होगा। इसलिए आज आप सभी के सामने मेघदूत वाचन, जो कि पूरे मंदाक्रांता छंद में लिखा हुआ है, और मंदाक्रांता छंद जो है वो भैया उसका सूत्र कह लीजिए वो ये है कि मंदाक्रांता जलधि सडगैर अम्भोनतौ ताद्गुरु चेत् मंदाक्रांता जलधि सडगैर अम्भोनतौ ताद्गुरु चेत्। तो इसी स्वर में पढ़ते हैं। कश्चित् कांता विरह गुरुणां स्वाधिकारात् प्रमाता सापेनास्तं गमितमहिमा वर्षभोगेण भर्तु यच्छश्चक्रे जनकतनया स्नानपुण्योदकेषु स्निग्धछाया तरुषु वसतिं रामगिर्याश्रमेषु तस्मिन्नाद्रौ कतिचिदबला विप्रयुक्तास्तकामी नीत्वामाशान् कनकवलय व्रंशरिक्ता प्रकोष्ठ आषाढस्य प्रथमदिवसे मेघमाश्लिष्टशानुं वप्रक्रीडा परिणतगज प्रेक्षणीयं ददर्श तस्य स्थित्वा कथमपि पुरा कौतुकाधान हेतो अंतर्वाष्पाश्चिरमनुचरो राजराजस्य दध्यो मेघालोके भवति सुखिनो अन्यथा वृत्तिचेतः कंठाश्लेषा प्रणयिनि जने किं पुनर्दूरसंस्थे प्रत्यासन्ने न भाषिदयिता जीवितालम्बनार्थी प्रत्यासन्ने न भाषिदयिता जीवितालम्बनार्थी जिमुतेन स्वकुशलमयीं हारयिष्यन् प्रवृत्तिं सप्रत्यग्रैकुटजकुसुमै कल्पितार्घाय तस्मै प्रीतः प्रीति प्रमुखवचनं स्वागतं व्याजहार धूमज्योतिसलिलमरुतां सन्निपात क्व मेघ सन्देशार्था क्व पटुकरडै। प्राणिभिः प्रापणीया इत्यशोक्यात् परिगणयन् गुह्यकस्तं ययाचे कामर्ता हि प्रकृतिकृपणा चेतना चेतनेषु जातं वंशे भुवनविदिते पुष्करावर्तकानां जानामि त्वं प्रकृतिपुरुषं कामरूपं मघोरा तेनार्थे त्वं त्वयि विधिवशाद् दूरबन्धुर्गतोऽहं यञ्जमोघावरमधिगुणे नाधमे लब्धकामा सन्तप्तानां त्वमसि शरणं तत्पयोदप्रियाय सन्देशं मे हरधनपति क्रोधविश्लेषितस्य गन्तव्या ते वसतिरलका नाम यक्षे स्वराणां बाह्योद्यानस्थितहरशिरश्चन्द्रिकादौतहर्म्या त्वमरूढं पवनपदवीम् उद्गृहीतालकान्ता प्रेक्षिष्यन्ते पथिकवनिता प्रत्ययाद्वाश्वसत्यः कसनद्धे विरहविधुरां त्वयि उपेक्षेत जायां न साधन्योऽप्यहमिव जनो यपराधीनवृत्ति तं च अवश्यं दिवसगणना तत्परमेकपत्नी अव्यापन्नाय विहतगति राक्षसी भ्रातृजाया असबन्धकुसुमसदृशं प्रायशोऽयङ्गनानाम् असद्यपाति प्रणयहृदयं विप्रयोगेरुडाधि मन्दं मन्दं नोदति पवन चानुकूलो यथा त्वां वामश्चायं नदति मधुरं चातकास्ते सगन्ध गर्भाधानक्षणपरिचयन् आनूनमाबद्धमाला सेविष्यन्ते नयनसुभगं खे भवन्तं बलाक कर्तुं यच्च प्रभवति महिं उच्छीलान्द्रमाबन्ध्या चक्षुत्वा त्रे श्रवणसुभगं गर्जितं मानसोत्का अकैलासाद्विसकिशलय छेदपाथेयवन्ता सम्पत्स्यन्ते नभसि भवतो राजहंसा सहाय अपृच्छस्व प्रियसखयमुं तुङ्गमालिङ्ग्यशैलं। वन्दैः पुंसां रघुपतिपदैरङ्कितं मेखलाशु काले काले भवति भवतो यस्य संयोगमेत्य स्नेहव्यक्तिश्चिरविरहजं मुञ्चतो बाष्पमुष्णं मार्गस्तावशृणि कथयत सत्प्रयाणानुरूपं सन्देशं मे तदनु जलद श्रोष्यसि श्रोत्रपेयं खिन्नखिन्नशिखरशिरिषुपदं न्यस्य गन्तासि यत्र क्षीण क्षीण परिलघुपय श्रोत्रसां चोपभूय अद्रिशृङ्गं हरति पवन किंस्तुदित्योन्मुखीभिः दृष्टोत्साहश्चकितचकितं मुग्धसिद्धाङ्गनाभिः स्थानादस्मात् सरसनिचूलात् पतो उत्पतोदङ्मुखं खं दिग्नागानां पथि परिहरन् स्थूलहस्यावलेपान् रत्नछाया व्यतिकर इव प्रेक्ष्यमेतत्पुरस्तात् वल्मीकाग्रात् प्रभवति धनु खण्डमाखण्डलस्य येन श्यामं वपुरतितरां कान्तिमापश्यते ते वर्हेणेव स्फुरितरुचिना गोपवेशस्य विष्णु त्वय्ययतं कृषिफलमिति भ्रूविलासानभिज्ञैः प्रीतिस्निग्धैर्जनपदवधूलोचनैः पीयमाना सद्यशिरोत्कषणसुरभिः श्रोत्रमारुह्यमालं किञ्चित् पश्चाद् वज्रलघुगतिर्भूय एवोत्तरेण त्वामासारा प्रशमितवनो लोपप्लवं साधुमूर्ध्ना वक्षत्यध्वश्रमपरिगतं शानुमानाम्रकूटः न क्षुद्रोऽपि प्रथमसुकृता पेक्षया संश्रयाय प्राप्तिमित्रे भवति विमुखः किं पुनर्यस्तथोचै छन्नोपान्तः परिणतफल द्योतिभिः कानदावे त्वय्यारूढे शिखरमचल स्निग्धवेणी समाणे नूनं यास्यस्त्यमरमिथुना प्रेक्षणीयामवस्थां मध्ये श्यामास्तन इव भुवः शेषविस्तारपाण्डु स्थित्वास्तस्मिन् वनचरवधू। भुक्तकुञ्जे मुहूर्तं तोयोत्सर्गद्रुततरगतिस्तत्परं वर्त्मतीर्णा रेवाद्राक्षस्युपलविषमे विन्ध्यपादे विशीर्णा भक्तिक्षेदैरिव विरचितां भूतिमङ्गे गजस्य तस्यासिक्तैर्वनगजमदैर्वाशितं वान्तवृष्टिर्जम्बुकुञ्जा प्रतिहरयं तो तोयमादाय गच्छे अन्तःसारघनतुलयितुं नानिलसक्षति त्वां रिक्तसर्वो भवति हि लघु पूर्णता गौरवाय। नीपं दृष्ट्वा हरितकपिशं केसरैरर्धरूढै राविर्भूता प्रथममुकुला कन्दलेश्चानुकक्षं जग्ध्वाराण्डेष्वधिकशुरभिं गन्धमाघ्राय चोर्व्या शारङ्गास्ते जललवमुच सूचयिष्यन्ति मार्गं सारङ्गास्ते जललवमुच सूचयिष्यन्ति मार्गम। मेघदूत पूर्व मेघ के प्रथम खंड में 1 से 21 श्लोक तक यह वाचन भाग प्रथम है। अगला श्लोक वाचन द्वितीय भाग में लेकर के उपस्थित होऊंगा। तब तक के लिए नमस्कार।